श्रीशाकम्भरीकवचं। शक्र उवाच। शाकम्भर्यास्तु कवचं सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे कथय षण्मुख। स्कन्द उवाच। शक्रशाकम्भरी देव्याः कवचं सिद्धिदायकं कथयामि महाभाग शृणु सर्वशुभावहम्। अस्य श्रीशाकम्भरीकवचस्य स्कन्दऋषिः शाकम्भरी देवता अनुष्टुप्छन्दः चतुर्विधपुरुषार्थसिद्ध्यर्थे जपे विनियोगः। ध्यानं शूलं खड्गं च डमरुं तथा नाम भयप्रदां सिंहासनस्थां ध्यायामि देवीं शाकम्भरीमहम्। शाकम्भरी शिरः पातु नेत्रे मे रक्तदन्तिका कर्णौ मे नन्दजाः पातु नासिकां पातु पार्वती ओष्ठौ पातु महाकाली महालक्ष्मीश्च मे मुखं महासरस्वती जिह्वां चामुण्डावतु मे रथान् कालकण्ठसतीकण्ठं भद्रकाली करद्वयं हृदयं पातु कौमारी कुक्षिं मे पातु वैष्णवी नाभिं मेवतु वाराही ब्राह्मी पार्श्वे ममावतु पृष्ठं मे नारसिंही च योगीशा पातु मे कटिम्। ऊरु मे पातु वामोरुः जानुनी जगदम्बिका जङ्घे मे चण्डिका पातु पादौ मे पातु शाम्भवी शिरः प्रभृति पादान्तं पातु मां सर्वमङ्गला रात्रौ पातु दिवा पातु त्रिसन्ध्यं पातु मां शिवा गच्छन्तं पातु तिष्ठन्तं शयानं पातु शूलिनी राजद्वारे च कान्तारे खड्गिनी पातु मां पति संग्रामे संकटे वादे नद्युत्तारे महावने ब्राह्मणेनात्मशूलस्य पातु मां परमेश्वरी गृहं पातु कुटुम्बं मे पशुक्षेत्रधनादिकं योगक्षेमं च सततं पातु मे बनशङ्करी। इतीदं कवचं पुण्यं शाकम्भर्या प्रकीर्तितं यस्त्रिसन्ध्यं पठिच्चक्र सर्वापद्भिः समुच्यते तुष्टिं पुष्टिं तथारोग्यं सन्ततिं सम्पदं च शं शत्रुक्षयं समाप्नोति कवचस्यास्य पाठतः। शाकिनी डाकिनी भूतबालग्रह महाग्रहाः नश्यन्ति दर्शनात्रस्ताः कवचं पठतस्तद्विदम्। सर्वत्र जयामाप्नोति धनलाभं च पुष्कलं विद्यां वाक्पटुतां चापि शाकम्भर्याः प्रसादतः। आवर्तनसहस्रेण कवचस्यास्य वासव यद्यत्कामयतेभीष्टं तत्सर्वां प्राप्नुयाद्ध्रुवम्। इति स्कन्दपुराणे स्कन्दप्रोक्तं शाकम्भरीकवचं समाप्तम्।